समनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्म निजमन्दरमन्दराय हीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्दमाख्यो द्रुहिणच्छाय भवस्तदीयवाच धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितो लसिताननं विभो त्वं वपुरावेशकुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्री दयितां नवाभिपुत्रीः कपिलं च सुतं स्वमेव पश्चाते स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारतोपदिष्टः समगात्कर्दममागति प्रतीक्षं मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिवृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादं स पुनः स्वदुपासनप्रभावादयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरत्येव पतेषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवासीत् निजभर्तृगिरा भवन्निषेवा निरतायामत देवहूत्यां कपिलस्वमजायता जनानां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वास्ममुपासितं जनन्यैः कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदात् मदिरिघगुणशक्ता बन्धकृत्वेष्वसक्ता त्वमृतकृदुपरुन्ते भक्तियोगस्तु शक्तिं महदनगमुलभ्य भक्तिरेवाद्रसाद्या कपिलतनुरुति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्कारा च मात्रा च भूतानि अपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः कपिलतनुरुति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैः नार्जते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणार्थं भजेरन्ये मदनुभजनतत्त्वालोचनै चापि पेयादे कपिलतनुरुति त्वं देवहूत्यै नमो न्यगादीः विमलमतिरुपातैः आसनादैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरुति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोग प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरुति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चिता तैर्कुटुम्बं प्रतिदिनमनुपुष्णन् सृजितो बाललाली विशतिः गृहसक्तो यातनामय्यभक्तः कपिलतनुरुति त्वं देवहूत्यै न्यगादीः युवति जठरकिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयो लङ्घ्य बालं
पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणोदोपगामी मयि निहितमकामं कर्मदूतत्पतार्थं कपिलतनुरुचित्वं देवहूत्येन गादीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वङ्गतो योगिसङ्गैः विमलमतिरतासु भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुतीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादस्वभक्तिं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।